जलगंधेश्वर शिवाय नमः पुष्पदीपं दर्शयामि ओम सर्वस्यात्मै सर्वसिद्धिः सर्वमेव तेनाप्नोति सर्वं जयति ओम रहस्यामक्षं तपद्विद्रवट्टें दुष्टभोजुक्तमुद्गवीरं केन्द्रस्तोमेन पञ्चदशेन पञ्चमिदं वाधेन सकरेण रक्षां तत्परक्षां धारयामि भूतिप्रसमायुक्तं नागवल्ली संयुक्तं ताम्बूलबृहच्चदा कदलीफलताम्बूल नालिकेरकण्ठद्वयं नैवेदयामि आचमनीयं समर्प्य योपां पुष्पं वेद पुष्पवान् प्रजावाहन् सुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावाहन् सुमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् यस्संवत्सरस्यायुधनं वेद आपो वै संवत्सरस्यायुधनं एवं वेद योऽक्षणाभं प्रतिष्ठितां वेद प्रत्येवतिष्ठति राजाधिराजाय प्रसङ्गसागमे नमो वयं वै श्रवणाय कुर्महे समे कामान् कामहावाचमग्यं कामेश्वर वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः तत्पुत्रीं विघासनादित्य जनगन्धेश्वरपरशिवाय नमः वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि ओम अग्निमीहिले पुरोहितं यज्ञस्तदेव मृत्युजं ओदाहारं रत्नधादामं हरिः ओम दिशेत्वाच्यत्वा वाजवत्सदेवो वत्सविदा प्रार्थयतु जष्टतमा जगन्मने हरिः ओम अग्नहायाय विदये गणानो अभ्युदादये विहोदासस्य परिगषे हरिः ओम शन्नो देवी रवित्रयापो भवन्तु वेदये तयोरविश्रवन्तुनाः अदानपूर्णमासंयाः क्यास्यामः प्रातःतिरोत्रं धृत्वा अन्यमनायं मनीया अग्नेवानन्ददातिनगरस्योणमग्नं पणयति स्वस्ति प्रजाभ्यः परिपालयन्तां याज्ञेन मार्गेण भगीमयीषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु।